आप्यायस्व समेत ते विश्वतः सोमवृष्णीयं भवावाजस्य सङ्गते इति क्षीरेण स्नपयामि। दधिक्रावण्णोकारिषं जिष्णोरस्वस्य वाजिनः सुरभिणो मुखाकर्त्प्रण आयुगं शीतार्षतु इति दध्ना स्नपयामि। शुक्रमसि ज्योतिरसि तेजोसि देवो वत्स वितोत्पुना त्वच्छिद्रेण पवित्रेण वसो सूर्यसरश्मिभिः इति आज्येन स्नपयामि। ॐ मधुवातारताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधिः मधुनक्तमतोषसि मधुमत्पाद्यवगुमृजः मधुदौर्यस्तनः पिता मधुमानो वनस्पतिर्मधुमागुमस्सु सूर्यः माद्दीर्घाभो भवन्तु नः इति मधुना स्नपयामि। ॐ स्वादुः पवस्य दिव्याय जन्मने स्वाधुरिन्द्राय सुहवीतु नाम्ने स्वाधिर्मित्राय वरुणाय वायवे बृहस्पतये मधुमा मधाभ्य इति शर्करेण स्नपयामि। ॐ या फलनीर्या फला पुष्पायास्य पुष्पणेः बृहस्पतिगुसूतास्थानो मुञ्चद्गुहंसः इति फलोदकेन स्नपयामि। अथ शुद्धोदकस्नानं तापोहिष्ठामयो भवस्तानुमूर्जे दधातनामहेरणाय चक्षसे यो विश्वतमो रसस्तस्य भाजीयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मथा आपोजन यथाचनः। श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः इति शुद्धोदकस्नानम्। नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौर्याय च नमः पाद्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नातिभवे भव स्वां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो धघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। वैदिक श्री विद्यापीठ मंडप सीतावाहि सर्वाभ्यो देवताभ्यो सहित श्री महामाया शिवाचंडिका पंचायत देवता सहित कार्तीक मासोत्सवांगत्वेन आवाहित सर्वाभ्यो देवताभ्यो सहित गणपति सुब्रह्मण्य धर्मशास्त्रा सहित श्री विशालाक्षी अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः इति कर्पूरानंद नीराजनं दर्शयामि।